नीलाद्रौ शङ्खमध्ये शतदल कमले रत्नसिंहासनस्थं सर्वालङ्कारयुक्तं नवघनरुचिरं संयुतं चाग्रजेन भद्रायाः वामपार्श्वे रथचरणयुक्तं ब्रह्मरुद्रेन्द्रवन्द्यम् देवानां सारमिसं स्वजनपरिवृतं ब्रह्मदारु स्मरामि ब्रह्मदारु स्मरामि ब्रह्मदारु स्मरामि। चतुर्भुजो जगन्नाथः कण्ठशोभितकौस्तुभः पद्मनाभो देवगर्भश्चन्द्रसूर्यविलोचनः जगन्नाथो लोकनाथो नीलाद्रिसः परोहरिः दीनबन्धुर्दया सिन्धुः कुर्पलूर्जनरक्षकः कम्बुपानिश्चक्रपाणिः पद्मनाभो नरोत्तमः जगतां पालको व्यापी सर्वव्यापी सुरेश्वरः लोकराजो देवराजः शत्रुभूपश्च भूपतिः नीलाद्रिपतिनाथश्च अनन्तः पुरुषोत्तमः। अर्घ्योऽध्यायः कल्पतरुर्विमला प्रीतिवर्धनः बलभद्रो वासुदेवो माधवो मधुसूदनः दैतारिः पुण्डरीकाख्यो वनमाली बलप्रियः ब्रह्मविष्णुर्वस्निवंशो मुरारिः कृष्णकेशवौ श्रीरामो सच्चिदानन्दो गोविन्दः परमेश्वरः विष्णुर्जिष्णुर्महाविष्णु प्रभविष्णुर्महेश्वरः लोककर्ता जगन्नाथो महिकर्ता महाजसः महर्षिः कपिलाचार्यो लोकोचारी सुरोहरिः। आत्मा च जीवपालश्च सुरः संसारपालकः एकोनेको मम प्रियो ब्रह्मवादी महेश्वरः द्विभुजाश्च चतुर्बाहु सप्तबाहु सहस्रकः पद्मपत्र विशालाख्य पद्मगर्भपरो हरिः वेद्यो वैद्यः सदा योगी सत्यः सत्यपराक्रमः हिरण्यो नाभः सुतपः विरहा मधवो मधु सर्वदर्शी विमुक्तात्मा पवनः पावनो नलः आनन्दो नन्दनो नन्दः कामः कामप्रदः प्रभुः।
दैत्यनाशनः चतुर्मूर्तिश्चतुर्बाहुश्चतुराननसेवितः पद्महस्तश्चक्रपाणिः शङ्खहस्तो गदाधरः महावैकुण्ठवासी च लक्ष्मीप्रीतिकरः सदा अजः सर्वेश्वरः सिद्धः नरो नारायणो हरिः हरो हर प्रियः स्वामी वरारोह महातपः रामो विराजो वेदांगो वेदवित् कविः उपेन्द्र वामनो प्रांशु कृष्णकाळी मलापः देशनाथः प्रीतिदश्च सर्वदेव प्रियङ्करः वियद्व्यापी दारुरूपश्चन्द्रसूर्यविलोचनः गुप्तगङ्गोपलब्धिश्च तुलसी प्रीतिवर्धनः जगदीश श्रीनिवासः श्रीपतिः श्रीगदाग्रजः वेदो वेदविदव्यङ्गो राघवो मधुसूदनः सौम्यः सौम्यप्रदः स्रष्टः शरणागतपालकः नीलाचलपतिः श्रीमानुपद्रवविनाशकृत् पतितपावनश्चक्री पतितो धरणाप्रियः सरस्वती मूलाधारः श्रीवत्सः श्रीदयानिधि प्रजापतिर्भुवपतिर्भार्गवो नीलसुन्दरः जोगमाया गुणरूपो जगज्जोनिसुरो हरिः आदित्यः प्रलयोधारी आदौ संसारपालकः सहस्रबाहुः सर्वङ्गः सहस्राख्यः सहस्रपात् सर्ववासी श्रियवासी तीर्थदेवो महारथः प्रसन्नश्च प्रसादश्च पवित्रं सर्वपावनः गुहकान्तो निजः सर्गः सत्पुरुषश्च युगाधिपः कुर्पाभीष्टः पद्मपाणिरमूर्तिर्जगदाश्रयः पद्मनाभो निराकारो निर्लिप्तः पुरुषोत्तमः कुर्पाकारः जगद्व्यापी श्रीकरः शङ्खशोभितः समुद्रकुटिगम्भीरो देवता प्रीतिदः सदा पद्मनाभो महगर्भो गोचर्मवसनो हरिः पतितजनसन्त्राता पतितजनरक्षकः धाता शक्रश्च विष्णुश्च कालो ब्रह्मा पितामहः ईश्वरः परमः कृष्णः सहायः वासवोमरः
गजपति ब्रह्मचारी पुरन्दरः आकाशो वायुमूर्तिश्च ब्रह्ममूर्तिर्जले स्थितः ब्रह्मा विष्णुर्दुष्टिपाल परमो मूर्तदायकः परमानन्दसम्पूर्णः पुण्यदेहः परायणः श्रीकृष्णः करुणासिन्धुः प्राणबन्धुः प्रियं वदः श्रीराम सुदामबन्धुर्दया सिन्धुः कृपामयः ख्यातिमान् सर्वगुणाथो भक्तहर्षविवर्धनः नखज्योतिः शरबिन्दुः सिन्धुबिन्दुकृतः प्रभुः ज्ञानदो मुख्यदो देव त्रिविध पापनाशकः अज्ञाततिमिरन्धस्य ज्ञानदो भक्तिदः प्रभुः सर्वज्ञः सर्वतत्त्वज्ञो वेदज्ञो वेदवन्दितः अन्तरज्ञस्त्रिकालज्ञो गुणज्ञो गुणसागरः धनी च धनदाता च धनगर्भो महेश्वरः पाशपाणिः सर्वजीवः सर्वसंसाररक्षकः देवकर्ता ब्रह्मकर्ता वसिष्ठो ब्रह्मपालकः जगत्पतिः सुराचार्यो जगद्व्यापी जितेन्द्रियः महामूर्ति विश्वमूर्तिर्महाबुद्धिः पराक्रमः सर्वबीजार्थचारी च द्रष्टा वेदपतिः सदा सर्वजीवाश्च जीवाश्च गोपतिर्मरुताङ्पतिः मौनबुद्धिरहङ्कारः कामादि क्रोधनाशनः कामदेवः कामपालः कामाङ्गः कामवल्लभः शत्रुनाशी कृपासिन्धुः कृपालु परमेश्वरः श्रीकृष्णो जगतधारो विश्वधारो धराधरः धर्मधारो गुणाधारो सत्यधारो जगद्गुरुः ज्ञानाधारो मूलाधारः शङ्खचक्रगदाधरः दयाधारः कृपाधारो भक्त्याधारः प्रियङ्करः विद्याधारः कर्णाधारो निस्तर भवसागरः सर्वेषां मङ्गलाधारः अपरः गुणसागरः देवत्राता देवमाता भ्रातबन्धुः पिता सखा बालबुधस्तनुरूपो विश्वकर्मा बलो बलः अनेकामूर्तिः सततं सत्यवादी सताङ्गतिः लोकब्रह्म बृहद्ब्रह्म स्थूलब्रह्म सुरेश्वरः
कुशलवरदाता च अनिरुद्धप्रियोत्तमः सद्यः पापहरो देव अशेष दुःखनाशकः धर्मज्ञः सर्वमन्त्रज्ञः स्त्रीवर्ग फलदायकः तन्त्रज्ञो मन्त्रदाता च धाममात्रप्रदायकः जगद्व्यापी सदाचारी सर्वभूतश्च भूपतिः दुर्गपालः क्षेत्रनाथो रतिसोरतिनायकः बलि विश्वबलचारी बलदो बलिवामनः दरहासः शरचन्द्रः परमः परपालकः अकारादिमकारान्तो मध्योकारः स्वरूपधृक् स्तुतिस्थायी सोमपाश्च स्वाहाकारः स्वधाकारः उदरः परमाधार उद्धर्ता परमेश्वरः कल्पवृक्षः कुर्पाध्यक्षो जक्षरक्षः कुर्पामयः विदग्धश्चतुराध्यक्षो त्रैलोक्यलोकतारकः पञ्चाख्यः पुण्डरीकाख्यो सुकटाख्यो मनोहरः पङ्कजाख्यो विशालाख्यो सुकटाख्यो गुणोत्तमः विश्वधरो विश्वम्भरो नारायणः परात्परः मत्स्यः कूर्मो वराहश्च नरसिंहश्च वामनः परशुरामो महावीर्यो रामो दशरथात्मजः देवकीनन्दनः श्रेष्ठो नृहरिर्नरपालकः वनमाली देहधारी पद्ममाली विभूषणः मल्लिकामलधारी च जात्योत्प्रियः सदा बृहत्पिता महपीता ब्राह्मणो ब्राह्मणप्रियः आद्याक्षरः प्रणवाश्च अनादिरादिरीश्वरः कौमुदकीधरो देवः श्रीधरः परमेश्वरः लोकपतिर्धरापतिर्भूपतिर्जगताङ्पतिः वसुन्धरापतिर्नाथो खपतिः सतताङ्पतिः विश्वपतिर्यज्ञपतिः प्रजापतिः जगत्पतिः रामो दशरथी रामः श्रीरामः कमलेख्यनः पुण्योत्तमः परब्रह्म सालग्राम जनार्दनः श्रीमन्नारायण रामः शरणागतपालकः करणं कारणं कर्ता प्रधानः पुरुषोत्तमः धन्योगण्यः कुर्पवंश्च ब्रह्मण्यो दीनपालकः
जगन्मयो जगन्मान्यो दीनेशो विश्वमोहनः त्रिभुवनत्राणकारी कृष्णः पतितपावनः नारायणः परं ब्रह्म पुनः ब्रह्म सनातनः निरञ्जनो निराकारो ज्योतिरूपो विचक्षणः क्षेत्रवासी तीर्थनाथः सत्यवादी जितेन्द्रियः स्वेच्छामयः कृपामयः सत्यो नित्यः सनातनः कल्पराजः खगपतिर्देवेशो देववल्लभः परमात्मा बलोराज्ञं माङ्गल्यं सर्वमङ्गलः। सर्वबलो देहधारी राज्ञं च बलदायकः नानापक्षी पतङ्गानां पावको परिपालकः वृन्दावन बिहारी च नित्यस्थलविहारकः क्षेत्रपालो मानवश्च भुवनो भवपालकः सत्त्वं रजस्तमो अहंकार परोऽपि च आकाशङ्गहरविः सोम धरित्री धरणीधरः निश्चिन्तो जोगनिद्राश्च उर्पालुः देहधारकः सहस्रशीर्ष श्रीविष्णुर्नित्यो जिष्णुर्निरालयः। हर्ता च धाता च सत्रदीख्यादिपालकः कमलाख्यः स्वयंभूतः कृष्णवर्णो वनप्रियः कल्पद्रुमः पादपारि कल्पकारी स्वयं हरिः देवानां च गुरुः सर्व देवरूपो नमस्कृतः निगमागमचारी च कृष्णगम्यः स्वयं यशः नारायणो नराणां च लोकानां प्रभुरुत्तमः जीवात्मा परमात्मा च जगद्वन्द्यः परो यमः भूतवासी परोख्यश्च सर्ववासी चराश्रयः। भागीरथिर्मनो बुद्धिर्भवमूर्त्युः परिस्थितः संसार प्राणैप्रीतः संसाररक्षकः सदा नानावर्णधरो देवो नानापुष्पविभूषणः नन्दध्वजो ब्रह्मरूपो गिरिवासी गणाधिपः मायाधरो वर्णधारी योगी सहस्रीधरो हरिः महाज्योतिर्महावीर्यो बलवंश्च बलोद्भवः भूतकूटभवनो देवो ब्रह्मचारी सुराधिपः सरस्वती सुराचार्यः सुरदेवः सुरेश्वरः।
अष्टमूर्तिधरो रुद्र इच्छामूर्तिः पराक्रमः महानागपतिश्चैव पुण्यकर्मा तपश्चरः दीनपो दीनपालश्च दिव्यसिंहो दिवाकरः अनभोक्ता स भोक्ता च हविर्भोक्ता परोपरः मन्त्रदो ज्ञानदाता च सर्वदाता परो हरिः परर्थी परधर्मा च सर्वधर्मा नमस्कृतः क्षमादाश्च दयादाश्च सत्यदा सत्यपालकः कंसारिः केशिनाशे च नाशनो दुष्टनाशनः पाण्डव प्रीतिदश्चैव परमः परपालकः जगद्धाता जगत्कर्ता गोपगोवत्सपालकः सनातनो महाब्रह्म फलदः कर्मचारिणां परमं परमानन्दः परर्धिः परमेश्वरः शरण्यः सर्वलोकानां सर्वशास्त्रपरिग्रहः धर्मपूर्तिर्महाधर्मा धर्मात्मा धर्मबान्धवः मनकर्ता महाबुद्धिर्महामहिमदायकः भूर्भुवस्सुः महामूर्तिर्भीमो भीमपराक्रमः पथ्यभूतात्मको देव पथ्यमूर्तिः परात्परः विश्वकारो विश्वगर्भः सुरः च सुरेश्वरः भुवनेशः सर्वव्यापी भवसो भवपालकः दर्शनीयश्चतुर्वेदः शुभङ्गो लोकोदर्शनः श्यामलः सन्तमूर्तिश्च सुसन्तश्चतुरोत्तमः समप्रीतिश्चर्कप्रीतिर्जजुषोऽथर्वणप्रियः श्यामचन्द्रश्चतुर्मूर्तिश्चतुर्बाहुश्चतुर्गतिः महाज्योतिर्महामूर्तिर्महाधाम महेश्वरः अगस्तिवरदाता च सर्वदेव पितामहः प्रह्लादस्य प्रीतिकरो ध्रुवाभिमानतारकः मण्डितः सुतनुर्गाता साधुभक्तिप्रदायकः ओङ्कारश्च परं ब्रह्म ॐ निरालम्बनो हरिः सद्गतिः परमो हंसो जीवात्मा जननायकः मनश्चिन्त्यश्चित्तहारी मनोज्ञश्च पराधिकः ब्राह्मणो ब्रह्मजातीनां इन्द्रियाणां गतिप्रभु त्रिपदादुर्ध्वसम्भूतो विराटश्च सुरेश्वरः
जगद्बन्धुर्मनोजज्ञातकारकः मुखसम्भूतविप्रस्तु बाहुसम्भूतराजकः पुरवैश्यः पदोद्भूतः शूद्रो नित्योपनित्यकः ज्ञानिमानी वर्णदश्च सर्वदा सर्वभूषितः अनादिवर्णसन्देहो नानाकर्मोपरिस्थितः श्रद्धादि धर्मसन्देहो ब्रह्मदेहः स्मिताननः। सम्भरारिर्वेदपतिः सुपूर्तः सत्त्ववर्धनः सकलं सर्वभूतानां सर्वदाता जगन्मयः सर्वभूतहितैषी च सर्वप्राणिहिते रतः सर्वदा देहधारी च बटुको बटुगः सदा सर्वकर्म विधाता च ज्ञानदः करुणात्मकः पुण्यसम्पत्तिदाता च कर्ता हर्ता तथैव च सदा नीलाद्रिवासी चोनताश्च पुरन्दरः नरो नारायणो देवो निर्मलो निरुपद्रवः। ब्रह्मशम्भुः सुरश्रेष्ठः कम्बुपाणिर्बलोऽर्जुनः जगद्धाता चिरायुश्च गोविन्दो गोपवल्लभः देवो देवो महाब्रह्म महाराजो महागतिः अनन्तो भूतनाथश्च अनन्तो भूतसम्भवः समुद्रपर्वतानां च गन्धर्वाणां तथाश्रयः श्रीकृष्णो देवकी पुत्रो मुरारिर्वेणुहस्तकः जगत्स्थायी जगद्व्यापी सर्वसंसारभूतिदः रत्नगर्भो रत्नहस्तो रत्नाकरसुतापतिः। कन्दर्परक्षाकारी च कामदेव पितामहः कोटिभास्कर संज्योतिः कोटिचन्द्र सुशीतलः कोटिकन्दर्पलावण्यः काममूर्तिर्बृहत्तमः मथुरापुरवासी च द्वारिको द्वारिकापतिः वसन्त ऋतुनाथश्च माधवः प्रीतिदः सदा श्यामबन्धुर्घनश्यामो घनघनसमाद्युतिः ध्यानातीतो गुणातीतो वेदातीतो जगन्मयः ज्ञानातीतो जोगातीतो चिन्तातीतो जगद्गुरुः। अनाथ नाथ अच्युतो नन्दसूतो जगत्प्रियः यशोदापुत्रः श्रीयुक्तः सत्यो नित्यः सनातनः स्वे
स्वेच्छामयः कृपामयो रसमयः सुखास्पदः चिदानन्दमयश्चैव अभय श्रीपदद्वयः सर्वधर्ममयो देवो निर्विकारो निरामयः गुणालयो गुणाकारो ज्योतिर्मयः गुणार्णवः ऋषभः केशवो देवः सुखदेव प्रियः प्रभु उद्धव सुग्रीवनाथ केशवो दीनबान्धवः विधिर्विधाता विश्वात्मा अधिकर्ता विश्वरक्षकः मन्त्रदाता गतिर्दाता ज्ञानदाता गतिप्रदः आत्मारामो गतिर्दाता परमात्मा खिनार्तिः सर्वात्मा सर्वभूतात्मा प्राणात्मा विश्वभद्रकः अधिष्ठाता सिद्धिदाता फलदाता सुरेश्वरः भक्तिदाता मुक्तिदाता विघ्नहर्ता जनार्दनः सत्यवादी नित्यसिद्धिर्विधिदर्पविनाशकः श्रीहरिर्भवकाण्डारी दर्पहारी गदाधरः अजपूज्यः शिवपूज्यः सुवर्णरुचिराम्बरः पञ्चजन्यः शङ्खधारी महामान्यः कृपाम्बुधिः अकयो भक्तकयस्थः कालज्ञानी महावटुः परार्थमूर्तिराचालो विविक्तः श्रुतिसागरः उदर कीर्तिरुद्योगी वाङ्मयः सदसन्मयः नक्षत्रमालिनकेशः स्वाधिष्ठानः षडाश्रयः सुरेन्द्रः कारणं कर्मं कर्मकृत्कर्म्यध्योक्षजः ध्येयो दुर्योधराधीशः सङ्कल्पः सर्वरीपतिः कालकर्ता कालशेषो वासुदेवः पुरुष्टुतः निधनगर्भो निर्व्याजो गिरिशो व्यालमर्दनः वामनो दुष्टदमनो योगीशो गरुडध्वजः नरसिंहो महाभीमो ज्योतिमान् पुरुषोत्तमः करुणं करुणो व्यासः पापः शान्तिवर्धनः संन्यासी शास्त्रतत्त्वज्ञो मन्दराद्रिनिकेतनः बदरीनिलयः शान्तस्तपस्वी वैदुतप्रभः भूतवासो गुहावासः श्रीनिवासः श्रियापतिः तपोवासो मुदावासः सत्यवासः सुरार्चितः पुरुषः पुष्करः पुण्यः पुष्कर
पराख्यो महेश्वरः पुण्यमूर्तिः पुराणज्ञः पुण्यदः पुण्यवर्धनः शङ्खी चक्री गदी सारङ्गी लाङ्गली मुसली हली किरीटी कुण्डली हरी मेखली कवची ध्वजी जोधा जिता महावीर्य शत्रुजित् शत्रुतापनः अनंत कल्पवासी च कल्पसाखी च कल्पकृत् सत्यनाथ सत्यचारी सत्यवादी सदा स्थितः। चतुर्मूर्तिश्चतुर्बाहोश्चतुर्युगपतिर्भवः रामकृष्ण युगान्तश्च बलभद्रो बलो बली लक्ष्मीनारायणो देवः शालग्रामशिला प्रभु प्राणपानः समानश्च दानव्यानौ तथैव च जगन्नाथं लोकनाथं पठते जः सदा शुचिः कलिकालोद्भवं पापं तत्क्षणात् तस्य नास्यति पञ्चात्मा पञ्चत्वं च शरणागतपालकः यत्किञ्चित् दूर्ष्यते लोके तत्सर्वं जगदीश्वरः जगदीशो महद्ब्रह्म जगन्नाथाय ते नमः।